धाता पुरस्ताद्यो मुदा जहार योग्रवोक्तान प्रतिष्ठश्च तत्र तमेवं विद्वानमृत इह भवति नन्न पन्थायनाय अज्ञेन यज्ञमायजन्त देवाः तानि धर्माणि कृतमन्यथं देहनाकर्महिमानशतन्त्रे यत्र पूर्वे शस्ता सन्ति देवाः आदुपाशम्भूता विधिवैरशाच विश्वकर्मण समर्वदधाति तश्च त्वष्टाविदपूर्वमेति तत्पुरुषस्य विश्वभाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसा परस्तात् तमेव विद्वानमृतय्य भवति नन्न पन्था सिद्धिकायनाय प्रजापतिश्चरति गर्भयन्तः अजायमान बहुधा विजायत तस्य धीरा परिजानन्ति योनिं मोरीचीनां पदमिच्छन्ति वेदसा